दशमस्कन्धः अथ 83तमोऽध्यायः 83rd chapter from sloka 17. लक्ष्मणा उवाच ममापि राज्ञच्युत जन्म कर्म श्रुत्वा मुहुर्नारद गीतमासः चित्तं मुकुन्दे किल पद्महस्तया वृतस्तु सम्मृश्य विहाय लोकपान् ज्ञात्वा मम मतं साद्विपिता दुहित्रिवत्सलः बृहत्सेन इति ख्यातः तत्रोपायमचीकरत् यथा स्वयंवरे राज्ञिमत्स्यः पार्थेप्सया कृतः अयं तु बहिराच्छन्नो दृश्यते सजले परम् श्रुत्वैतत्सर्वतो भूपा आययुर्मत्पितुः पुरम् सर्वास्त्रशस्त्रतत्त्वज्ञाः सौपाध्याया सहस्रशः पित्रा सम्पूजिता सर्वे यथा वीर्यं यथा वयः आददुस्तशरं चापं वेधुं पर्षति मध्यः आदाय व्यसृजन् केचित् सज्जं कर्तुमनीश्वराः
आकोटिज्यां समुत्कृष्य पेतुरेके मुनाहताः आदाय व्यसृजन् केचित् सत्यं कर्तुमनीश्वराः आकोटिज्यां समुत्कृष्य पेतुरेके मुनाहताः तज्यं कृत्वा परे वीरामागताम्बष्टचेदिपाः भीमो दुर्योधनः कर्णः नाविन्दन् तत् अवस्थितिम् सत्यं कृत्वा परे वीरामागताम्बष्टचेदिपाः भीमो दुर्योधनः कर्णः नाविन्दन् तदवस्थितम् मत्स्याभासं जले वीक्ष्य ज्ञात्वा च तदवस्थितिम् पार्थो यत्तोऽसृजद्वानं नाचिनत् पस्पृशे परम् राजन्येषु निवृत्तेषु भग्नमानेषु मानिषु भगवान् धनुरादाय सज्जं कृत्वाथ लीलया राजन्येषु निवृत्तेषु भग्नमानेषु मानिषु भगवान् धनुरादाय सज्जं कृत्वाथ लीलया तस्मिन् सन्धाय विशिखं मत्स्यं वीक्ष्य सकृज्जले चित्वेषु नापातयत्तं सूर्ये चाभिजिति स्थिते तस्मिन् सन्धाय विशिखं मत्स्यं वीक्ष्य सकृज्जले चित्वेषु नापातयन्तं सूर्ये चाभिजिति स्थिते विविदुन्दुभयो नेदुः जय शब्दयुता भुवि देवाश्च कुसुमासारान्मुमुचुर्हर्षविह्वलाः तद्रङ्गमाविशमहं कलनूपुराभ्याम् पद्भ्यां प्रगृह्य कनकोज्ज्वलरत्नमालाम् नूत्ने निवीय परिधाय च कौशिकाग्र्ये
सौव्रीडः सवदना कबरीधृतस्रक् उन्नीय वक्त्रमुरुकुन्तलकुण्डलद्विङ्गण्डस्थलं शिशिरः राज्ञो निरीक्ष्य परिदर्शनकैर्मुरारेः हंसेऽनुरक्तहृदया निदधे स्वमालाम् तावन् मृदङ्गपटः शङ्खभेर्यानकादयः निमेदुर्नटनर्तक्यः न नृतुर्गायका जगुः एवं वृते भगवती मयेशे नृपयूथपाः न सेहिरे याज्ञसेनी स्पर्धन्तो हृच्छयातुराः मां तावत् रथमारोप्य हयरत्नचतुष्टयम् तार्ङ्गमुद्यम्य सन्नद्धः तस्तावाजौ चतुर्भुजः दारुकश्चोदयामास काञ्चनोपस्करं रथम् निशतां भूभुजां राज्ञिमृगाणां मृगराडिव तेन्वसज्जन्त राजन्या निषेधुं पथि केचन
संयत्ता उद्धृते श्वासा ग्रामसिंहा यथा हरिम् तेषार्गच्युतबाणोगैः कृत्तबाह्वङ्घ्रिकन्धराः निपेतुः प्रधने केचित् एके सन्त्यज्य दुद्रुवुः ततः पुरीं यदुपतिरत्यलङ्कृताम् रविच्छतध्वजपटचित्रतोरणाम् कुशस्थलीं दिवि भुवि चाभिसंस्तुताम् समाविशत्तरणिरिव स्वकेतनम् पिता मे पूजयामास सुहृत् सम्बन्धि बान्धवान् महार्घवासोऽलङ्कारैः शय्यासनपरिच्छदैः दासीभिः सर्वसम्पद्भिः बटे भरतवाजिभिः आयुधानि महार्घाणि ददौ पूर्णस्य भक्तितः आत्मा रामस्य तस्येमा वयं वै गृहदासिकाः सर्वसङ्गनिवृत्त्याधा तपसा च बभूविम महिष्य ऊचुः
भौमं निहत्य सगनं युधितेन रुद्धा ज्ञात्वा तनक्षितिजये जितराजकन्याः निर्मुच्य संस्कृति विमोक्षणमनुस्मरन्ति पादाम्बुजं परिनिनाय य आप्तकामः न वयं साध्वि साम्राज्यं स्वाराज्यं भौज्यमप्युत वैराज्यं पारमेष्ट्यं च आनन्त्यं वा हरेः पदम् कामयामः एतस्य श्रीमत्पादरजश्रियः कुङ्कुमगन्धाढ्यं मूर्धनावोढुं गदाभृतः रजस्त्रियो यद्वाञ्छन्ति पुलिन्द्यः तृणवीरुधः गावश्चारयतो गोपाः पादस्पर्शं महात्मनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे त्रशीतितमोऽध्यायः उत्तरार्धे